संस्कृत ईपीजी पाठशालायां भवतीनां च स्वागतं करोमि। अहमस्मि डॉक्टर शिवशंकरमिश्रः, संस्कृतविभागाध्यक्षः, कोटद्वारस्थ राजकीयस्नातकोत्तरमहाविद्यालयस्य उत्तराखण्डस्थस्य। अद्यहं तर्कसंग्रहग्रन्थस्य हेत्वाभासप्रकरणम् अभिलक्ष्य अध्यापयिष्ये। भवन्तः सर्वेपि जानन्ति, न्यायदर्शने प्रसिद्धानि सन्ति चत्वारि प्रमाणानि। प्रथमं प्रत्यक्षप्रमाणं, ततः अनुमानप्रमाणं, ततः उपमानप्रमाणं, अनन्तरं शब्दप्रमाणं च। प्रत्यक्षप्रमाणस्य विषये पूर्वं चर्चा संजाता। अनुमानप्रमाणविषयिणीपि चर्चा सामान्यतया संजाता। इदानीं हेत्वाभासानां परिचयः प्रदीयते। कस्तावत् हेत्वाभासः? न्यायदर्शने यद् द्वितीयम् अनुमानप्रमाणमस्ति तत् अत्यन्तं महत्त्वपूर्णं प्रमाणम्। एतस्य अनुमानप्रमाणस्य महती प्रतिष्ठा न्यायशास्त्रे। प्रत्यक्षपरिकलितमप्यर्थम् अनुमानेन बभूत्सन्ते तर्करसिकाः इत्यादि वचनेन अनुमानप्रमाणस्य माहात्म्यं प्रदर्शितं भवति। अनुमानं नाम अनुमितिकरणम्, अर्थात् अनुमितिज्ञानाय अनुमानस्य आवश्यकता भवति। अनुमानं विना जीवनस्य किमपि कार्यं भवितुं न शक्यते। अतः सकलकार्यसिद्ध्यर्थम् अनुमानप्रमाणस्य परमावश्यकता जीवने लोके च अनुभूयते। एतद् अनुमानविषये यदा अस्माभिः चिन्त्यते तदा अनुमानस्य सर्वविधज्ञानाय पक्षज्ञानम् अपेक्षितं भवति, सपक्षज्ञानम् अपेक्षितं भवति, विपक्षज्ञानम् अपेक्षितं भवति, पक्षधर्मतायाः ज्ञानम् अपेक्षितं भवति, व्याप्तेः ज्ञानम् अपेक्षितं भवति, परामर्शस्य च ज्ञानम् अपेक्षितं भवति, साध्यस्य ज्ञानम् अपेक्षितं भवति, हेतोः ज्ञानम् अपेक्षितं भवति। तदानीमेव अनुमानस्य सम्यक् ज्ञानं भवितुं शक्यते। अनुमानज्ञानानन्तरमेव अनुमितिः, यतः अनुमितिकरणम् अनुमानम् इति प्रसिद्धम्। अनुमितेः तदानीमेव बोधः यदा अनुमानपरिचयः। तर्हि एतत् सर्वम् अनुमितेः अवबोधनाय यद् अनुमानवाक्यम् अस्ति तत् विस्तरेण चिन्तनीयं भवति। अनुमानवाक्यं यथा पर्वतः वह्निमान् धूमात्। अत्र पर्वतः इति पक्षः, वह्निः इति साध्यः, धूमः इति हेतुः। अनुमानवाक्येषु हेतुद्वारा साध्यस्य पक्षे सिद्धिः क्रियते। यथा अत्र धूमद्वारा वह्नेः साधनं पर्वते क्रियते। पर्वते धूमं विलोक्य तत्र धूमस्य जनको यो वह्निः तस्य साधनं क्रियते। अनुमान ज्ञानाय सद्धेतोः ज्ञानं परमावश्यकम्। यदि हेतुः सद्धेतुः नास्ति तदा स हेतुः साध्यस्य पक्षे साधकाय सर्वथा असमर्थो भवति। सद्धेतुः एव साध्यं पक्षे साधयति। अतः कः हेतुः सद्धेतुः, कस्तावत् असद्धेतुः इति अस्मिन् पत्रे विस्तरेण विचारणीयं भविष्यति। तर्कसंग्रहे सभ्यविचारविरोधसत्प्रतिपक्षसिद्धबाधिताः पञ्चहेत्वाभासाः निरूपिताः। एतेषां पञ्चविधहेत्वाभासानाम् अत्र अस्मिन् प्रकरणे विस्तरेण पृथक् पृथक् विचारः भवति। कुत्र सभ्यविचारः, कुत्र विरोधः, कुत्र सत्प्रतिपक्षः, कुत्र असिद्धः, कुत्र च बाधः
एतेषां समेषां हेत्वाभासानां विस्तरेण परिचयः अत्र उपस्थाप्यते। अनुमानप्रक्रियायाम् अनुमानवाक्यस्य विद्यते अतिशयं महत्त्वम्। अनुमानवाक्यं तावत् पक्षसाध्यहेतूनां समुच्चयो भवति। अर्थात् यत्र पक्षः साध्यो हेतुश्च एते त्रयोऽपि भवन्ति तद् अनुमानवाक्यं भवति। यथा पर्वतो वह्निमान् धूमात्। अत्र पर्वतपक्षक वह्निसाध्यक धूमहेतुकम् इदम् अनुमानवाक्यम्। अत्र अस्मिन् अनुमानवाक्ये पर्वतः पक्षत्वेन विराजते। अथ को नाम पक्षः इति जिज्ञासायाम् उच्यते अन्नंभट्टपादैः संदिग्धसाध्यवान् पक्षः। अर्थात् यत्र साध्यस्य संदेहो भवति स पक्षः भवति। यथा धूमवत्ते हेतौ पर्वतः। तदुक्तं न्यायबोधिन्यां साध्यप्रकारक संदेहविशेष्यत्वं पक्षत्वं। संदेहश्च पर्वतो वह्निमान् न वा इत्याकारकः। अत्र वह्निमत्वं साध्यं तच्च पर्वते संदिग्धम् इति। सपक्षः निश्चितसाध्यवान् सपक्षः। यथा तत्रैव महानसम् इति तर्कसङ्ग्रहस्य मूलम्। यत्र साध्यस्य निश्चयो भवति सपक्षो भवति। अर्थात् साध्यप्रकारक निश्चयविशेष्यत्वं सपक्षत्वम् इति। अत्र सपक्षलक्षणे निश्चितेति पदं पक्षे अतिव्याप्तिवारणाय प्रदत्तम्। अन्यथा पक्षस्य साध्यवत्वात् तत्रातिव्याप्तिर्भवेत्। संक्षेपतः यत्र साध्यस्य निश्चयेन ज्ञानं भवति स एव सपक्षपदेन व्यपदिश्यते। इदानीं कस्तावद् विपक्षः इति प्रतिपाद्यते। विपक्षः निश्चितसाध्याभाववान्। यथा महाहृदः इति मूले तर्कसङ्ग्रहः। यत्र साध्यस्य अभावो निश्चितो भवति स विपक्षपदेन व्यपदिश्यते। अर्थात् साध्याभावप्रकारक निश्चयविशेष्यत्वं विपक्षत्वं। निश्चयश्च हर्दो वन्यभाववान् इत्याकारकः। अत्र विपक्षलक्षणे साध्य इति पदं सपक्षे अतिव्याप्तिवारणाय प्रदत्तं। पक्षे च अतिव्याप्तिनिरासाय निश्चितेति विशेषणं। तथा च सपक्षे अतिप्रसक्तिनिवारणाय लक्षणे अभाव इति विशेषणम्। अर्थात् केवलं निश्चितसाध्यवान् इति विपक्षलक्षणे कृते सपक्षे अतिव्याप्तिः तत्र साध्यवत्ता निश्चयात्। अतः अभाव इति विशेषणं। तथा सति न सपक्षे दोषः। हेत्वाभासनिरूपणम्। तर्कसङ्ग्रहे सव्यभिचार विरुद्ध सत्यप्रतिपक्ष असिद्ध बाधिताः पंचहेत्वाभासाः इति निरूपिताः। पंचहेत्वाभासा इत्यत्र पंच इति संख्यानिर्धारणम्। हेत्वाभासा इति लक्षणपरम्। तत्र व्युत्पत्तिद्वयं दृश्यते। दोषपरम् एका व्युत्पत्तिः, अपरा च दुष्टपरम्। हेतोराभासा इति हेत्वाभासा दोषपरम्। हेतुवद् आभाषन्ते इति हेत्वाभासाः दुष्टपरम्। आभासशब्दः दोषपरः। ज्ञानाभासः सुखाभासः इत्यादौ ज्ञानदोषः अज्ञानं, सुखाभासः दुःखं, सुखसदृशं सुखवत् प्रतीयमानं दुःखं। तथा च हेतोः आभासाः इत्यनेन हेतुदोषाः निरूपिताः। दोषवत्वं दुष्टत्वम् इति दुष्टहेतवः। दोषवत्वं च दोषविषयक ज्ञानविषय प्रकृतहेतुतावच्छेदकसम्बन्धेन। दोषाः व्यभिचारादयः। तद्विषयकज्ञानं साध्याभावद्वृत्तिर्हेतुः इति व्यभिचारज्ञानं। तद्विषयः व्यभिचारः। तत्प्रकृतहेतुः साध्याभावद्वृत्तिहेतुः। हेतुता हेतौ हेतुतावच्छेदकं धूमत्वादिः। एतादृशपरम्परासम्बन्धः
दोष विषयक ज्ञान विषय प्रकृत हेतुतावच्छेदकत्व संबंधेन दोष विशिष्टो हेतुः इति दुष्टस्य स्वरूपम्। दोषाः पंच सभ्य विचार विरोध सत्प्रतिपक्ष असिद्धि बाधाः। अन्नं भट्टपादानां मते हेतोर्दोषा हेत्वाभासाः दुष्टहेतवश्च हेत्वाभासाः। तत्र हेतुदोषरूप हेत्वाभासस्य सामान्यलक्षणं दीपिकायां दीपिकाकारेण एवं विहितम्। अनुमिति प्रतिबंधक यथार्थज्ञान विषयत्वं हेत्वाभासत्वम् इति हेत्वाभास सामान्यलक्षणम्। अत्र अनुमिति इति पदम् अनुमिति तत्करणान्यतर परं तद्वत्वञ्च पूर्वोक्त संबंधेन ज्ञेयम्। अर्थात स्वविषयक ज्ञान विषय प्रकृत हेतुतावच्छेदकत्व संबंधेन। पर्वतो निर्वह्निः इति बाधभ्रमस्य पर्वतो वह्निमान् इत्यनुमिति प्रतिबंधकत्वात् तद्विषय वन्यभावादौ अतिव्याप्तिः अतः उक्तं यथार्थीति। तथा च हर्दो वह्निमान् इत्यनुमितिं प्रति वन्यभाववान् हर्दः इति यथार्थज्ञाने जाते सति हर्दो वह्निमान् इत्यनुमितिः न जायते। तथा च तद्ज्ञानम् अनुमितेः प्रतिबंधकम्। तस्य ज्ञानस्य विषयरूपो हेतुदोष एव हेत्वाभासः। वस्तुतस्तु अनुमिति प्रतिबंधकं न सर्वेषां हेत्वाभासानां साधारणं लक्षणं भवितुं शक्नोति। यतः सत्प्रतिपक्षो बाधश्च इत्येतौ एव अनुमितेः प्रतिबंधकौ। अन्ये तु हेत्वाभासाः अनुमितिकरणस्यैव प्रतिबंधकाः न तु अनुमितेः। तथा च हेत्वाभासाः अनुमितेः अनुमितिकरणस्य वा प्रतिबंधकाः भवन्ति। हेतोर्दोषाः हेत्वाभासाः इति मते व्यभिचारः विरोधः असिद्धिः सत्प्रतिपक्षः बाधश्च इत्येतेषां दोषाणां ज्ञानम् अनुमितेः अनुमितिकरणस्य वा विरोधी इति एते पंचदोषाः हेत्वाभासाः भवन्ति। दुष्टाः हेतवो हेत्वाभासाः इति मते सव्यभिचारः विरुद्धः सत्प्रतिपक्षः असिद्धः बाधितश्च इत्येते पंचदुष्टा हेतवो हेत्वाभासा इति वक्तव्यम्। तथा च अन्नं भट्टपादाः सव्यभिचार विरुद्ध सत्प्रतिपक्षासिद्धबाधिताः पंचहेत्वाभासाः इति निरूपिताः। तत्र प्रथमोऽयं हेत्वाभासः सव्यभिचारः। सद्धेतोः पंचधर्माः भवन्ति। पक्षसत्वं सपक्षसत्वं विपक्षासत्वं असत्प्रतिपक्षत्वं अबाधितत्वं च। तत्र अन्वयव्यतिरेकी हेतौ एते सर्वे एव धर्माः भवन्ति। केवलान्वयी हेतौ विपक्षासत्वरूपं धर्मं विहाय अन्ये चत्वारो धर्माः विराजन्ते। एवं केवलव्यतिरेकी हेतौ अपि सपक्षसत्वं विहाय अन्ये चत्वारो धर्माः तिष्ठन्ति। यत्र साध्यम् अनुमीयते स पक्षः। पक्षे हेतोः विद्यमानत्वं हेतोः पक्षसत्वं। यत्र हेतुसाध्ययोः सामानाधिकरण्यं निश्चितं स सपक्षः। सपक्षे हेतोर्विद्यमानत्वं हेतोः सपक्षसत्वं। यत्र साध्यस्य अभावः पूर्वमेव निश्चितः स विपक्षः। विपक्षे हेतोः अविद्यमानत्वं हेतोः विपक्षासत्वं। यस्य हेतोः तुल्यबलविरोधी अपरो हेतुरूपः प्रतिपक्षो नास्ति तस्य हेतोः एतादृश प्रतिपक्षरहितत्वम् एव असत्प्रतिपक्षत्वम्। येन हेतुना अनुमेयस्य साध्यस्य अभावो बलवत्प्रमाणान्तरेण अनिश्चितः स हेतोः अबाधितः तस्य धर्मः अबाधितत्वम्। तत्र यैः धर्मैः कश्चन हेतुः सद्धेतुर्भवति तेषां मध्ये कस्यापि धर्मस्य अभावे सति हेत्वाभासो भवेत्। तत्र विपक्षासत्वस्य अभावे
अनैकान्तिकः सव्यभिचारो वा सपक्षसत्त्वस्य अभावे विरुद्धः पक्षसत्त्वस्य अभावे असिद्धः असत्प्रतिपक्षत्वस्य अभावे सत्प्रतिपक्षः प्रतिपक्षितो वा अबाधितस्य अभावे कालात्ययापदिष्टः कालातीतः बाधितो वा इति हेतोः पंचविधलक्षणाभावे पंचविधा हेत्वाभासाः तदुक्तम् अनैकान्तो विरुद्धस्याप्यसिद्धः प्रतिपक्षितः कालात्ययापदिष्टस्य हेत्वाभासास्य पंचधा। प्रथम हेत्वाभासः सव्यभिचारः स च त्रिविधः साधारणः असाधारणः अनुपसंहारी च। सव्यभिचार एव अनैकान्तिकः उच्यते। ऐकान्तिकः सद्धेतुः अनैकान्तिकः सव्यभिचार हेत्वाभासः। अनैकान्तिकः सव्यभिचारो व्यभिचारदोष विशिष्टो वा यो हेतुः न ऐकान्तिकः एकस्मिन् एव पक्षे न निश्चितः कदाचित् साध्याधिकरणे कदाचित् साध्याभावाधिकरणे वा कदाचित् सपक्षे वर्तते कदाचित् विपक्षे वा स हेतुः अनैकान्तिकः सव्यभिचारो वा तस्मिन् च हेतौ व्यभिचाररूपो दोषो वर्तते। साधारणः तत्र साध्याभावद्वृत्तिः साधारणो अनैकान्तिकः यथा पर्वतो वह्निमान् प्रमेयत्वात् प्रमेयत्वस्य वन्यभाववती हृदे विद्यमानत्वात् इति तर्कसंग्रहः मूलम्। तत्र साध्याभावद्वृत्तिहेतुः साधारणव्यभिचारः यथा पर्वतः वह्निमान् प्रमेयत्वात् अत्र साध्यो वह्निः साध्याभावः वन्यभावः साध्याभाववत् जलहृदः तत्र वृत्तिः प्रमेयत्वहेतुः इति व्यभिचारः। तदवत्त्वम् उक्तसम्बन्धेन प्रमेयत्वे जातम् इति प्रमेयत्वस्य व्यभिचारित्वं सिद्ध्यति। व्यभिचारदोषेण पूर्वपक्षव्याप्तिः अर्थात् साध्याभावत् अवृत्तिः इति व्याप्तिः प्रतिबद्धा भवति। साध्याभावत् अवृत्तिहेतुः इति पूर्वपक्षव्याप्तिः तत्प्रतिबन्धकं ज्ञानं साध्याभावत् वृत्तिहेतु इति ज्ञानम्। एतेन व्यभिचारज्ञानेन साध्याभावत् अवृत्तिहेतुः इति पूर्वपक्षव्याप्तिज्ञानं प्रतिरुद्धं भवति। अर्थात् व्यभिचारज्ञानेन पूर्वपक्षव्याप्तिज्ञानं प्रतिबद्धं फलम्। एवं असाधारणानुपसंहारीभ्यामपि व्याप्तिज्ञानं प्रतिबध्यते। द्वितीयस्तावत् सव्यभिचारः असाधारणः सर्वसपक्षविपक्षव्यावृत्तः पक्षमात्रवृत्तिः असाधारणः यथा शब्दो नित्यः शब्दत्वादिति। शब्दत्वं हि सर्वेभ्यो नित्येभ्यो अनित्येभ्यश्च व्यावृतं शब्दमात्रवृत्तिः यो हेतुः सर्वसपक्ष विपक्षव्यावृत्तः पक्षमात्रवृत्तिः अर्थात यो हेतुः पक्षमात्रे विद्यते न तो सपक्षे भवति न तो विपक्षे भवति स हेतुः असाधारण हेत्वाभासः। यस्तुभयस्माद् व्यावृत्तः स च साधारणो मतः इति कारिकावल्याम्। शब्दो नित्यः शब्दत्वात् इत्यत्र शब्दत्वरूपो हेतुः सर्वेभ्यः नित्येभ्यः अनित्येभ्यश्च व्यावृत्तः शब्दमात्रवृत्तिः। नित्यत्वरूपसाध्यस्य निश्चिते अधिकरणे आकाशादौ शब्दत्वहेतुर्नास्ति। नित्यत्वाभावरूपसाध्याभावस्य निश्चिते अधिकरणे घटादौ च शब्दत्वहेतुर्नास्तीति आकाशादिसपक्षे घटादिविपक्षे च शब्दत्वरूपहेतोः अविद्यमानत्वात् पक्षे शब्दे एव विद्यमानत्वात् उक्तानुमाने शब्दत्वहेतुः असाधारणव्यभिचारः। असाधारणं नाम सपक्ष विपक्ष व्यावृत्तः सत् पक्षमात्रवृत्तिः असाधारणः। सपक्षाभावात् अन्वय दृष्टान्ताभावः। असाधारणदोषेण दृष्टान्ताभावात् पूर्वपक्षव्याप्तिज्ञानं प्रतिरुद्धं भवति। तृतीयस्तावत् सव्यभिचारः अनुपसंहारी इति। अन्वय व्यतिरेक दृष्टान्तरहितो अनुपसंहारी
तथैवानुपसंहारी केवलान्वयी पक्षकः यथा सर्वम् अनित्यं प्रमेयत्वात् इत्यत्र सर्वम् इति पदेन पक्षः सूच्यते। तत्र अनित्यत्वं साध्यं प्रमेयत्वं च हेतुः। अत्र सर्वस्यापि पक्षत्वात् साध्यसन्देहवत्वम्। पक्षातिरिक्तस्य असिद्धेः व्याप्तिग्रहणस्थलस्य एव दृष्टान्तपदार्थत्वात् हेतुसाध्ययोः सामानाधिकरण्यग्रहस्थलान्तराभावात् हेतुना पक्षे साध्यस्य उपसंहारो न भवति। सपक्षे विपक्षे वा दृष्टान्तो नास्ति इति अन्वयव्याप्तिज्ञानस्य व्यतिरेकव्याप्तिज्ञानस्य च सामग्री नास्ति इति अत्र प्रमेयत्वरूपो हेतुः अनुपसंहारी। पक्षस्य केवलान्वयित्वे सर्वेषामेव पदार्थानां पक्षान्तर्गतत्वात् सर्वेषामपि हेतूनाम् अनुपसंहारित्वम्। अनुपसंहारी पक्षस्य केवलान्वयित्वे सर्वेषामेव पदार्थानां पक्षान्तर्गतत्वात् सर्वेषामपि हेतूनाम् अनुपसंहारित्वम्। अनुपसंहारी हेतुः व्यतिरेकव्याप्तिज्ञानस्य प्रतिबन्धकः। नव्यानां मते हेतुसाध्ययोः केवलान्वयित्वे अत्यन्ताभावाप्रतियोगित्वे वा हेतोः अनुपसंहारित्वम्। अत्यन्ताभावाप्रतियोगिसाध्यकत्वम् अनुपसंहारित्वम् इत्यर्थः। द्वितीयस्तावत् हेत्वाभासः विरुद्धनामकः हेत्वाभासः। तस्य विरुद्धस्य हेत्वाभासस्य लक्षणम् अन्नंभट्टेन एवं कृतम्। साध्याभाव व्याप्तो हेतुर्विरुद्धः यथा शब्दो नित्यः कृतिकत्वात्। कृतिकत्वं हि नित्यत्वाभावेन अनित्यत्वेन व्याप्तम्। विरोधो नाम साध्याभाव व्याप्तो हेतुर्विरुद्धः। अर्थात् साध्यस्य साधनाय यस्य हेतोः प्रयोगो विहितः स हेतुः यदि साध्याभावस्य साधको भवति तदा स विरुद्धो हेतुः भवति। यः साध्यवति नैवास्ति स विरुद्ध उदाहृतः। यो हेतुः साध्याभावस्यैव व्याप्तो भवति न तु साध्यस्य स हेतुर्विरुद्धः। यथा शब्दो नित्यः कृतकत्वात् इत्यत्र शब्दः पक्षः नित्यत्वं साध्यं कृतकत्वं च हेतुः। कृतकत्वरूपो हेतुश्च नित्यत्वाभावेन नित्यत्वविरोधिना अनित्यत्वेन व्याप्तः। न हि नित्यत्वविरोधिना कृतकत्वेन नित्यत्वं साध्यते इति अत्र कृतकत्वरूपो हेतुर्विरुद्धः। तस्मिन् च हेतौ विरोधरूपो दोषो वर्तते। तृतीयस्तावद्धेत्वाभासः सत्प्रतिपक्षः। यस्य साध्याभावसाधकं हेत्वन्तरं विद्यते सा सत्प्रतिपक्षः। यथा शब्दो नित्यः श्रावणत्वात् शब्दवत्। शब्दो अनित्यः कार्यत्वात् घटवत् इति तर्कसंग्रहस्य मूलम्। अर्थात् साध्यसाधक हेतुवत् साध्याभावसाधकं तुल्यबलविरोधी हेत्वन्तरं विद्यते सा सत्प्रतिपक्षः प्रकरणसमो वा हेतुः। विरुद्धयोः परामर्शे हेतोः सत्प्रतिपक्षता भवति। यथा शब्दो नित्यः श्रावणत्वात् शब्दत्ववत् इति व्याप्त्यनन्तरं नित्यत्वव्याप्य श्रावणत्ववान् अयं शब्दः इति परामर्शानन्तरेण प्रतिवादी शब्दस्य अनित्यत्वं प्रतिष्ठापयितुम् इच्छति। तथा उभयोऽपि हेतोः समानबलत्वात् तौ परामर्शौ परस्परप्रतिबन्धकौ इति न कापि अनुमितिः सिद्ध्यति। अतः शब्दो नित्यः श्रावणत्वात् शब्दत्ववत् इत्यत्र शब्दरूपे पक्षे नित्यत्वरूपं साध्यं श्रावणत्वरूपेण हेतुना अनुमीयते। तस्मिन्नेव शब्दरूपे पक्षे शब्दः अनित्यः कार्यत्वात् घटवत् इत्यनेन अनित्यत्वम् अनुमीयते। अतः उभयोः समानबलत्वात् श्रावणत्वरूपो हेतुः सतिप्रतिपक्ष हेत्वाभासः। यावद् एकतरहेतौ प्रमाज्ञानं न भवति तावत् उभयव्याप्ति प्रतिरुद्धे भवतः। यदा तु प्रकृतहेतौ प्रमानिश्चयो भवति तदा साध्याभावव्याप्तिसाधकः
प्रतिहेतुर्दुर्बलो भवति। तदा प्रकृतहेतुः बलवान् सन् प्रकृतसाध्यं साधयति। यावत् एकस्मिन् हेतौ प्रमातृज्ञानं न भवति तावत् उभयव्याप्त्योः प्रतिरोधः इति सतिप्रतिपक्षहेत्वाभासः। चतुर्थस्तावद् हेत्वाभासः आश्रयासिद्ध नामकः हेत्वाभासः। आश्रयासिद्ध स्वरूपासिद्ध व्याप्यत्वासिद्धान्यतमत्वम् असिद्धत्वम्। असिद्धस्त्रिविधः आश्रयासिद्धः स्वरूपासिद्धो व्याप्यत्वासिद्धस्येति इति तर्कसंग्रहः। आश्रयासिद्धिराद्या स्यात् स्वरूपासिद्धिरप्यथ व्याप्यत्वासिद्धिरपरा स्यात् असिद्धि अतस्त्रिधा इति कारिकावल्याम्। आश्रयासिद्धो नाम पक्षतावच्छेदक विशिष्ट पक्षा प्रसिद्धिः, अर्थात पक्षे पक्षतावच्छेदका भावः। यथा गगनारविंदम सुरभि अरविंदत्वात् अत्राश्रयासिद्ध हेत्वाभासः। गगनारविंदम इति पक्षः, सुरभित्वं साध्यम्, अरविंदत्वादिति हेतुः। सुरभित्व व्याप्य अरविंदत्वम् इति व्याप्तिः। तद्वान् परामर्शः, अर्थात सुरभित्व व्याप्य अरविंदत्ववत् गगनारविंदम् इति परामर्शः। अत्र अरविंदत्वरूपस्य हेतोः पक्षवर्तित्वं नास्ति, गगनारविंदरूपपक्षस्यैव असिद्धत्वात्। अत्र अरविंदत्वरूपस्य हेतोः आश्रयस्य पक्षस्यैव अभावात् अयम् आश्रयासिद्धो हेतुः। स्वरूपासिद्धः। द्वितीया सिद्धिहेत्वाभासः स्वरूपासिद्धः। स्वरूपासिद्धो यथा शब्दो अनित्यश्चाक्षुषत्वात् रूपवद् इति। अत्र चाक्षुषत्वं शब्दे नास्ति, शब्दस्य श्रावणत्वात् इति तर्कसंग्रहे अन्नंभट्टः। हेतुतावच्छेदका भाववान् हेतुः स्वरूपासिद्धः, अर्थात पक्षे हेत्वभावः स्वरूपासिद्धिः। यो हेतुः पक्षे स्वरूपतः एव असिद्धः, यत्र हेतुः वस्तुतः पक्षे न विद्यते स हेतुः स्वरूपासिद्धहेत्वाभासः। यथा शब्दो अनित्यः चाक्षुषत्वात्। अत्र शब्दः पक्षः, अनित्यत्वं साध्यं, चाक्षुषत्वं हेतुः। अत्र चाक्षुषत्वं हेतुः शब्दे पक्षे अप्रसिद्धम्, अतः चाक्षुषत्वाभावान् शब्दः इति स्वरूपासिद्धः। अनेन स्वरूपासिद्धहेत्वाभासेन परामर्शः प्रतिबद्धो भवति। तृतीयस्तावत् असिद्धहेत्वाभासः व्याप्यत्वासिद्धः। तृतीया सिद्धिहेत्वाभासः सोपाधिको हेतुर्व्याप्यत्वासिद्धः। साध्यव्यापकत्वे सति साधनाव्यापकत्वम् उपाधिः। साध्यसमानाधिकरणात्यन्ताभावा प्रतियोगित्वं साध्यव्यापकत्वं। साधनमन्निष्ठात्यन्ताभाव प्रतियोगित्वं साधनाव्यापकत्वं। यथा पर्वतो धूमवान् बह्निमत्वात् इत्यत्र आर्देन्धन संयोगः उपाधिः। तथा ही यत्र धूमः तत्र आर्देन्धन संयोगः इति साध्यव्यापकत्वं। यत्र वह्निः तत्र आर्देन्धन संयोगो नास्ति, अयो गोलके आर्देन्धन संयोगाभावात् इति साधनाव्यापकत्वम्। एवं साध्यव्यापकत्वे सति साधनाव्यापकत्वात् आर्देन्धन संयोगो उपाधिः। सोपाधिकत्वात् वह्निमत्वं व्याप्यत्वासिद्धम् इति तर्कसंग्रहः। व्याप्यत्वासिद्धिर्नाम व्याप्त्यसिद्धिः। यथा पर्वतः धूमवान् वह्नेः, अत्र धूमः साध्यो वह्निः हेतुः। अत्र धूमसाध्यं प्रति वह्निहेतुः सोपाधिकः, अतः व्याप्तिः असिद्धा। यतो हि उपाधिर्नाम साध्यव्यापकत्वे सति साधनाव्यापकत्वम्। अत्र धूमः साध्यः, तद्व्यापकः आर्देन्धन संयोगः। यतो हि यत्र यत्र धूमः तत्र तत्र आर्देन्धन संयोगः इति धूमसाध्यव्यापकत्वम् आर्देन्धन संयोगे जातम्। किन्तु यत्र यत्र वह्निः तत्र तत्र आर्देन्धन संयोगः इति न संभवति। यतो हि अयो गोलके वह्नेः सत्त्वेपि आर्देन्धन संयोगा भावात्। अतः साध्यव्यापकत्वे सति साधनाव्यापकत्वरूपोपाधेः आर्देन्धन संयोगे सति धूमसाध्यं प्रति वह्निहेतौ व्याप्तिः न सिद्धा। यतो हि साध्यस्य धूमस्य यो हि व्यभिचारी आर्देन्धन संयोगः तस्य व्यभिचारी वह्निः, अतः धूमव्यभिचारी वह्निः। एवं सति धूमस्य व्याप्तिः वह्नौ असिद्धा। यतः धूमसाध्यस्य यो व्यापकः आर्देन्धन संयोगः तस्य व्यभिचारी यदि वह्निः भवति तर्हि धूमस्य व्यभिचारी वह्निः सुतरां सिद्धः। अतः धूमस्य व्याप्तिः
वह्नौ असिद्धः इति व्याप्यत्वा सिद्धिः। यह हेतुः यत् साध्य व्यापक आर्देधन संयोगस्य व्यभिचारी भवति स वह्नि हेतुः धूम साध्यस्य व्यभिचारी सुतरां सिद्धः। अतः धूम साध्यस्य व्याप्तिः वह्नौ असिद्धा इति व्याप्यत्वा सिद्धिः। व्यर्थ विशेषण घटितो हेतुः व्याप्यत्वा सिद्धः इति तत्त्वचिन्तामणिकाराणाम् आशयः। पर्वतो वह्निमान् नीलधूमात् इत्यत्र नीलधूमस्य हेतोः नीलत्वविशेषणं व्यर्थम्। धूमत्वरूपेणैव धूमेः वह्नेर्व्याप्यत्वं सिद्ध्यति। नीलधूमत्वं तु वह्नेर्न व्याप्यत्वावच्छेदकम् इति तादृशधूमवह्नेः व्याप्तिर्न विद्यते इति अयं हेतुर्व्याप्यत्वा सिद्धः। अन्तिमस्तावद् अयं हेत्वाभासः बाधः। यस्य साध्याभावः प्रमाणान्तरेण पक्षे निश्चितः स बाधितः। यथा वह्निः अनुष्णो द्रव्यत्वादिति। अत्र अनुष्णत्वं साध्यं तदभाव उष्णत्वं स्पार्शन प्रत्यक्षेण गृह्यते इति बाधितत्वम् इति लिखितं तर्कसंग्रहे अन्नं भट्टेन। साध्याभाववान् पक्षः बाधः अर्थात् पक्षे यत् साध्यम् अनुमातुम् इष्यते तस्मिन्नेव पक्षे तस्यैव साध्यस्य अभावो यदि प्रमाणान्तरेण सिद्ध्यति तर्हि तत्रत्य हेतुः बाधितो भवति। यथा वह्निः अनुष्णो द्रव्यत्वात्। अत्र वह्नौ अनुष्णत्वं साध्यं किन्तु प्रत्यक्षेण अनुष्णत्वाभाववान् वह्निः इति सिद्धम्। अतः साध्याभाववान् पक्षः इति बाधः प्रत्यक्षेण सिद्धः। अनेन बाधेन अनुमितिः प्रतिरुद्धा भवति। अर्थात् बाधितस्य साक्षात् अनुमिति प्रतिबंधकत्वम्। एतेषु पंचविध हेत्वाभासेषु बाधसत्यप्रतिपक्षौ साक्षात् अनुमितेः प्रतिबंधकौ भवतः साध्याभाववत्ता निश्चय एव बाधः हर्दो वह्निमान् इत्यनुमितेः प्रतिबंधकः। प्राचीनमते साध्याभावानुमितेः सामग्रीरूपेण सतिप्रतिपक्षः अनुमितेः प्रतिबंधको भवति। नवीनमते साध्याभाव व्याप्यवत्ता निश्चय रूपेण सतिप्रतिपक्षः अनुमितेः प्रतिबंधको भवति। साध्यव्याप्य हेतुमान् पक्षः इति परामर्शे सत्येव अनुमितिर्भवति। साध्यव्याप्यवत्ता निश्चये तु अनुमितिः न भवति। अतो विरोधि परामर्श निश्चय एव सत्प्रतिपक्षरूपेण अनुमितेः प्रतिबंधको भवति। व्यभिचारादयस्तु त्रयो हेत्वाभासाः न साक्षात् अनुमितेः प्रतिबंधकाः अपितु परामर्श प्रतिबद्धद्वारैव अनुमितेः प्रतिबंधकाः भवन्ति। तत्र पुनः व्यभिचार विरोधौ व्याप्तिज्ञान प्रतिबंधेन परामर्श प्रतिबंधकौ भवतः। असिद्धिस्य पक्षधर्मता ज्ञान प्रतिबंधद्वारा परामर्श प्रतिबंधको भवति इति विचारः। अत्र अस्मिन् पाठ्यक्रमे पंचविध हेत्वाभासानाम् उदाहरणद्वारा दृष्टान्तद्वारा निरूपणं कृतमस्ति। हेत्वाभासज्ञानाय तावद् ये पञ्चधर्माः निरूपिताः हेतोः तेषामपि अत्र सम्यक् निरूपणं कृतं। कुत्र तावद् सव्यभिचारहेत्वाभासः सव्यभिचारे हेत्वाभासान्तर्गत कुत्र साधारणः कुत्र असाधारणः कुत्र अनुपसंहारी अच्च कुत्र विरोधनामकः हेत्वाभासः कुत्र सत्प्रतिपक्षः कुत्र असिद्धः असिद्धहेत्वाभासेऽपि कुत्र आश्रयासिद्धः कुत्र स्वरूपासिद्धः कुत्र व्याप्यत्वासिद्धः हेत्वाभासः अच्च बाधनामको हेत्वाभासः कुत्र भवति। एतत् सर्वं विस्तरेण उदाहरणद्वारा अत्र अस्मिन् प्रसंगे मया प्रतिपादितम्। अथ च अस्मिन्नेव प्रसंगे प्रकरणानुरूपम् अपेक्षितं पक्षस्य विचारः सपक्षस्य विचारः विपक्षस्यापि विचारः कृतः। धन्यवादः।